गणेशपुराणं क्रीडाखण्ड 63तमोऽध्यायः। शुकस्य दूरदेशगमनम्। दूतावुचुः देवान्तको महारौद्रो रौद्रैर्दैत्यैः समावृतः असंख्यैर्विविधैर्कालभीतिदैर्व्योममस्तकः। वयं तद्दर्शनभ्रान्तः पलाय्यत्वामुपागताः। नगरीवेष्टितराजन् यत्करिष्यसि तत्कुरु। कवच श्रुत्वा दूतमुखाद्राजा वृत्तान्तं समकम्पत। अतिम्लानतया यातो बालकं सविनायकम्। क्रीडन्तं शिशुमध्ये तं वृत्तान्तं सर्वमब्रवीत्। राजोवाच परब्रह्मन् नमस्तेऽस्तु लीलामानुषविग्रह। चराचर गुरो नानालीलाकर नमोऽस्तु ते। अनेकशो वयं त्रातास्त्वया बालस्वरूपिणा। इदानीमपि रक्षास्मान् अस्माद्देवान्तकात् प्रभो। कवच एवं सम्प्रार्थितस्तेन काशीराजेन बालकः। देहं कृत्वा विशालं स सिंहारूढो धनुष्करः। सिद्धिबुद्धियुतो गर्जन् नादयन् गिरिकन्दराः। तेजसा लोपयन् सूर्यं भमन्नग्निकणान्मुखात्। बाणं खड्गं च परशुं धनुर्हस्ते विधारयत्। नभो मार्गेण नगरात् बहिर्यातो विनायकः। स्वेडितेन स दैत्यानां मनांसि परिकम्पयन्। ददर्श दुष्टसैन्यं तं देवान्तकम् अमर्षणम्। असंख्यातास्तदा दैत्या बभ्रमुशलभा इव। दृष्ट्वा नानाविधं सैन्यं सिद्धिं प्रोवाच विघ्नराट्। एकाकिना न साध्येयं सेनानाविधीयत। स्वकीय साधितुं दैत्यं कुरु शीघ्रम् इदं वचः। कवच ततः सिद्धिर्नमस्कृत्वा परमात्माग्रे पङ्कजम्। देवान्तकं योधयितुं ययोचाथ जगर्ज च। निनादे सर्वजन्तूनां दैत्यानां भयदायिनी। चचाल शेषो द्यौश्चापि पर्वता वृक्षसञ्चयाः। तद्गर्जितमहारावैः प्रत्येषद्वैरनेकशः। सस्मार चाष्टसिद्धिसा ताश्च याता मुदान्विताः। अणिमा प्रथमं प्राप्ता गरिमा तदन्तरम्। महिमा लघिमा चापि सम्प्राप्ते तदन्तरम्। प्राप्तिश्चैव तु प्राकाम्यं वशित्वं च समाययो। ईशित्वं तदनुप्राप्तं तासां सैन्यम् अभूदनो।
गजाश्वरथपादान्तं नानायुधविराजितम् वर्षाकाले यथा नद्यः सागरं यान्ति सर्वतः तथा सैन्यं दशदिशो याति स्म युद्धलालसम् असंख्यवाद्यनिर्घोषं वीरशद्वैर्नदद्भृशम् कृतान्तसदृशान् वीरान् भूगोलप्राशनोत्सुकान् दृष्ट्वा देवान्तःकस्वान्तं चिन्तयामास चेतसि बालं क्षणेन शेष्यामीत्येवं युद्धाय चागतः अकस्मात् ईदृशं सैन्यं कुत एतत् विनिर्गतम् दृष्टं विचित्रसामर्थ्यं बालस्य मायया कृतम् मरिष्ये मारयिष्ये वा जीवत्स्याज्यो यशो नहि एवं वदति दैत्येन्द्रे सेनान्ये प्राब्रुवन् वचः वयं योत्स्यामहे सैन्ये रक्षपृष्ठं जयो भवेत् पीत्वा वाक्यामृतं तेषां हृष्टो देवान्तको ब्रवीत् सम्यग्युक्तं महावीर यान्तु युद्धाय यामि च जयोस्तु मम वाक्येन भवतां पुण्यकर्मणाम् आशिषं परिगृह्यैव नमस्कृत्वा सुरान्तकम् कर्दमो नाम दैत्योऽथ ययो व्यूहं रथाकृतिम् दीर्घदन्तो ययो चक्रव्यूहं परमदुर्जयम् गरिम्ना वीरमुख्यस्तु रचितं वीरमोहनम् प्रतिम्ना पालितं व्यूहं तालजङ्घो ययो मुदा महिम्ना रचितं व्यूहं यक्ष्मनामा समाययो प्राप्त्य विरचितं व्यहं ययो घण्टासुरो महान् प्राक्काम्यरचितं व्यूह रक्तकेशबलान्वितं कालान्तको ययो व्यूहं वशितारचितं परम् ईशितारचितं व्यूहं दुर्जयोभिययो बली एतेषां वचसा शक्यं वक्तुं सामर्थ्यमञ्जसा अष्टौ व्यूहान् युध्यन्त दैत्याष्टौ महाबलाः परस्परं विनिघ्नन्तः पराम्परमधुर्जयान् शरधारा विमुञ्चन्तो जलधारा यथा घनाः चिच्चिदुरुत्तमाङ्गाणि शस्त्रैर्नाविधैर्भटाः चिच्चिदुरुत्तमाङ्गाणि शस्त्रैर्नाविधैर्भटाः निहतैश्च तदा वौरैर्गजैरश्वैर्वसुन्धरा ऊरुभिर्जानुभीर्हस्तैश्चिन्नैरासीत् सुदुर्गमा खेटानि पुरतः कृत्वा जघ्नुपादांश्च केचन ओड्डीयगिरिवत् केचित् पेतोर्वीरेषु चूर्णितुम् रजोऽन्धकारे नाज्ञासीत् स्वीयं परस्परम् ततो निपेतो सहसा दैत्य
दैत्यदेवहता भुवि देवहताश्च दैत्याश्च कुर्वते भैरवाण्ड्रवान् कबन्धा योयोधुस्तत्र मुमोदश्चाप्सरोगणाः शुशुभो शस्त्रसङ्घातैः पुष्पिता किं शोकायथा शुक्रस्तत्र मृतान् दैत्यान् उज्जीवयति विद्यया अष्टव्यूहा ययुश्चिन्ता मृतशेषबलान्विताः ईशितायै ततः प्रोचुः सर्वे ते शुक्रचेष्टितम् तस्य क्रोधवशादेका कृत्यस्य निर्गता पुरः कटाक्षेन तया ज्ञप्ता भार्गवं तु निजे भगे कृत्वा तदान्तर्दधे सा पश्चात्त्याज बर्बरे तेन बर्बरदेशीयं यं तं बध्नन्ति मनीषिणः ततो मुमोदिरे देवा युयुधुश्च बलान्विताः निहन्यमाणा दैतेयाः पलायन पराययुः केचिच्च शरणं प्राप्ता रक्षेति चापरे प्रत्युचुर्देवगन्धर्वान् अणिमादिकृतांस्तदा कदा विजयिनो दैत्याः कदाचिद्देवतागणाः अभावन् युद्धनिरताः परस्परजयैषिणः द्वन्द्वयुद्धम् अभूद्घोरं तस्मिन्नुपरते युधि द्वन्द्वयुद्धम् अभूद्घोरं तस्मिन्नुपरते युधि इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते शुक्रत्यागो नाम 63तमोऽध्यायः।